नमः नमः शिवाय वरहराय नमः शिवाय भगनेत्रविदे नमः नमः शिवाय यज्ञाय नमः नमः शिवाय साक्षाय नमः नमः शिवाय अनन्ताय नमः नमः शिवाय नागाय नमः नमः शिवाय परमेश्वराय नमः नमः शिवाय परमेश्वराय नमः नमः शिवाय श्मशानवाटिकाय नमः नमः शिवाय परमेश्वराय नमः इति अष्टोत्तरशतनामावली पूजानि समर्पयामि కూడా ఓం శ్రీ మాత్రే నమః అని పలకాలి. ఓం అనాద్యాయ నమః ఓం శ్రీ మాత్రే నమః ఓం అక్షుభ్యాయ నమః ఓం అయోనిజాయ నమః ఓం ఆపత్తారిణ్యే నమః पुष्पपूजानि समर्पयामि ओमाग्रापगामि भवेदज्ञानागन्धेषु संयुतः आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् वेदाहमेदं पुरुषं महान्तो आदित्यवर्णं तमसस्तुपः नामानि कृतरास्ते आवाहि